नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि
तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्लुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्
विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोद्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्
विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्दुःखम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि